श्री सत्यनारायणाष्टोत्तरशतनामावली। ॐ सत्यदेवाय नमः। ॐ सत्यात्मने नमः। ॐ सत्यभूताय नमः। ॐ सत्यपुरुषाय नमः। ॐ सत्यनाथाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्ययोगाय नमः। ॐ सत्यज्ञानाय नमः। ॐ सत्यज्ञानप्रियाय नमः। ॐ सत्यनिधये नमः। ॐ सत्यसंभवाय नमः। ॐ सत्यप्रभुवे नमः। ॐ सत्येश्वराय नमः। ॐ सत्यकर्मणे नमः। ॐ सत्यपवित्राय नमः। ॐ सत्यमङ्गलाय नमः। ॐ सत्यगर्भाय नमः। ॐ सत्यप्रजापतये नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यसिद्धाय नमः। ॐ सत्याच्युताय नमः। ॐ सत्यवीराय नमः। ॐ सत्यबोधाय नमः। ॐ सत्यधर्माय नमः। ॐ सत्याग्रजाय नमः। ॐ सत्यसन्तुष्टाय नमः। ॐ सत्यवराहाय नमः। ॐ सत्यपारायणाय नमः। ॐ सत्यपूर्णाय नमः। ॐ सत्यौषधाय नमः। ॐ सत्यशाश्वताय नमः। ॐ सत्यप्रवर्धनाय नमः। ॐ सत्यविभवे नमः। ॐ सत्यज्येष्ठाय नमः। ॐ सत्यश्रेष्ठाय नमः। ॐ सत्यविक्रमिणे नमः। ॐ सत्यधन्विने नमः। ॐ सत्यमेधाय नमः। ॐ सत्याधीशाय नमः। ॐ सत्यक्रतवे नमः। ॐ सत्यकालाय नमः। ॐ सत्यवत्सलाय नमः। ॐ सत्यवसवे नमः। ॐ सत्यमेघाय नमः। ॐ सत्यरुद्राय नमः। ॐ सत्यब्रह्मणे नमः। ॐ सत्यामृताय नमः। ॐ सत्यवेदाङ्गाय नमः। ॐ सत्यचतुरात्मने नमः। ॐ सत्यभोक्त्रे नमः। ॐ सत्यशुचये नमः। ॐ सत्यार्जिताय नमः। ॐ सत्येन्द्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्युसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिक्पालाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्याम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसम्प्रादाय नमः। ॐ सत्यवहनये नमः। ॐ सत्यवायुवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यानन्दाय नमः। ॐ सत्याधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्योदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंष्ट्राय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्याम्बराय नमः। ॐ सत्याभरणाय नमः। ॐ सत्यायुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्याधृदाय नमः। ॐ सत्यभामावतारकाय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरणायुधाय नमः। ॐ सत्यदेवाय नमः। ॐ सत्यात्मने नमः। ॐ सत्यभूताय नमः। ॐ सत्यपुरुषाय नमः। ॐ सत्यनाथाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्ययोगाय नमः। ॐ सत्यज्ञानाय नमः। ॐ सत्यज्ञानप्रियाय नमः। ॐ सत्यनिधये नमः। ॐ सत्यसंभवाय नमः। ॐ सत्यप्रभुवे नमः। ॐ सत्येश्वराय नमः। ॐ सत्यकर्मणे नमः। ॐ सत्यपवित्राय नमः। ॐ सत्यमङ्गलाय नमः। ॐ सत्यगर्भाय नमः। ॐ सत्यप्रजापतये नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यसिद्धाय नमः। ॐ सत्याच्युताय नमः। ॐ सत्यवीराय नमः। ॐ सत्यबोधाय नमः। ॐ सत्यधर्माय नमः। ॐ सत्याग्रजाय नमः। ॐ सत्यसन्तुष्टाय नमः। ॐ सत्यवराहाय नमः। ॐ सत्यपारायणाय नमः। ॐ सत्यपूर्णाय नमः। ॐ सत्यौषधाय नमः। ॐ सत्यशाश्वताय नमः। ॐ सत्यप्रवर्धनाय नमः। ॐ सत्यविभवे नमः। ॐ सत्यज्येष्ठाय नमः। ॐ सत्यश्रेष्ठाय नमः। ॐ सत्यविक्रमिणे नमः। ॐ सत्यधन्विने नमः। ॐ सत्यमेधाय नमः। ॐ सत्याधीशाय नमः। ॐ सत्यक्रतवे नमः। ॐ सत्यकालाय नमः। ॐ सत्यवत्सलाय नमः। ॐ सत्यवसवे नमः। ॐ सत्यमेघाय नमः। ॐ सत्यरुद्राय नमः। ॐ सत्यब्रह्मणे नमः। ॐ सत्यामृताय नमः। ॐ सत्यवेदाङ्गाय नमः। ॐ सत्यचतुरात्मने नमः। ॐ सत्यभोक्त्रे नमः। ॐ सत्यशुचये नमः। ॐ सत्यार्जिताय नमः। ॐ सत्येन्द्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्युसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिकपालाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्याम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसम्प्रादाय नमः। ॐ सत्यवहनये नमः। ॐ सत्यवायुवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यानन्दाय नमः। ॐ सत्याधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्योदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंष्ट्राय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्याम्बराय नमः। ॐ सत्याभरणाय नमः। ॐ सत्यायुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्याधृदाय नमः। ॐ सत्यभामावतारकाय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरणायुधाय नमः। ॐ सत्यदेवाय नमः। ॐ सत्यात्मने नमः। ॐ सत्यभूताय नमः। ॐ सत्यपुरुषाय नमः। ॐ सत्यनाथाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्ययोगाय नमः। ॐ सत्यज्ञानाय नमः। ॐ सत्यज्ञानप्रियाय नमः। ॐ सत्यनिधये नमः। ॐ सत्यसंभवाय नमः। ॐ सत्यप्रभुवे नमः। ॐ सत्येश्वराय नमः। ॐ सत्यकर्मणे नमः। ॐ सत्यपवित्राय नमः। ॐ सत्यमङ्गलाय नमः। ॐ सत्यगर्भाय नमः। ॐ सत्यप्रजापतये नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यसिद्धाय नमः। ॐ सत्याच्युताय नमः। ॐ सत्यवीराय नमः। ॐ सत्यबोधाय नमः। ॐ सत्यधर्माय नमः। ॐ सत्याग्रजाय नमः। ॐ सत्यसन्तुष्टाय नमः। ॐ सत्यवराहाय नमः। ॐ सत्यपारायणाय नमः। ॐ सत्यपूर्णाय नमः। ॐ सत्यौषधाय नमः। ॐ सत्यशाश्वताय नमः। ॐ सत्यप्रवर्धनाय नमः। ॐ सत्यविभवे नमः। ॐ सत्यज्येष्ठाय नमः। ॐ सत्यश्रेष्ठाय नमः। ॐ सत्यविक्रमिणे नमः। ॐ सत्यधन्विने नमः। ॐ सत्यमेधाय नमः। ॐ सत्याधीशाय नमः। ॐ सत्यक्रतवे नमः। ॐ सत्यकालाय नमः। ॐ सत्यवत्सलाय नमः। ॐ सत्यवसवे नमः। ॐ सत्यमेघाय नमः। ॐ सत्यरुद्राय नमः। ॐ सत्यब्रह्मणे नमः। ॐ सत्यामृताय नमः। ॐ सत्यवेदाङ्गाय नमः। ॐ सत्यचतुरात्मने नमः। ॐ सत्यभोक्त्रे नमः। ॐ सत्यशुचये नमः। ॐ सत्यार्जिताय नमः। ॐ सत्येन्द्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्युसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिकपालाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्याम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसम्प्रादाय नमः। ॐ सत्यवहनये नमः। ॐ सत्यवायुवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यानन्दाय नमः। ॐ सत्याधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्योदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंष्ट्राय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्याम्बराय नमः। ॐ सत्याभरणाय नमः। ॐ सत्यायुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्याधृदाय नमः। ॐ सत्यभामावतारकाय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरणायुधाय नमः। ॐ सत्यदेवाय नमः। ॐ सत्यात्मने नमः। ॐ सत्यभूताय नमः। ॐ सत्यपुरुषाय नमः। ॐ सत्यनाथाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्ययोगाय नमः। ॐ सत्यज्ञानाय नमः। ॐ सत्यज्ञानप्रियाय नमः। ॐ सत्यनिधये नमः। ॐ सत्यसंभवाय नमः। ॐ सत्यप्रभुवे नमः। ॐ सत्येश्वराय नमः। ॐ सत्यकर्मणे नमः। ॐ सत्यपवित्राय नमः। ॐ सत्यमङ्गलाय नमः। ॐ सत्यगर्भाय नमः। ॐ सत्यप्रजापतये नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यसिद्धाय नमः। ॐ सत्याच्युताय नमः। ॐ सत्यवीराय नमः। ॐ सत्यबोधाय नमः। ॐ सत्यधर्माय नमः। ॐ सत्याग्रजाय नमः। ॐ सत्यसन्तुष्टाय नमः। ॐ सत्यवराहाय नमः। ॐ सत्यपारायणाय नमः। ॐ सत्यपूर्णाय नमः। ॐ सत्यौषधाय नमः। ॐ सत्यशाश्वताय नमः। ॐ सत्यप्रवर्धनाय नमः। ॐ सत्यविभवे नमः। ॐ सत्यज्येष्ठाय नमः। ॐ सत्यश्रेष्ठाय नमः। ॐ सत्यविक्रमिणे नमः। ॐ सत्यधन्विने नमः। ॐ सत्यमेधाय नमः। ॐ सत्याधीशाय नमः। ॐ सत्यक्रतवे नमः। ॐ सत्यकालाय नमः। ॐ सत्यवत्सलाय नमः। ॐ सत्यवसवे नमः। ॐ सत्यमेघाय नमः। ॐ सत्यरुद्राय नमः। ॐ सत्यब्रह्मणे नमः। ॐ सत्यामृताय नमः। ॐ सत्यवेदाङ्गाय नमः। ॐ सत्यचतुरात्मने नमः। ॐ सत्यभोक्त्रे नमः। ॐ सत्यशुचये नमः। ॐ सत्यार्जिताय नमः। ॐ सत्येन्द्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्युसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिकपालाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्याम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसम्प्रादाय नमः। ॐ सत्यवहनये नमः। ॐ सत्यवायुवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यानन्दाय नमः। ॐ सत्याधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्योदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंष्ट्राय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्याम्बराय नमः। ॐ सत्याभरणाय नमः। ॐ सत्यायुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्याधृदाय नमः। ॐ सत्यभामावतारकाय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरणायुधाय नमः। ॐ सत्यदेवाय नमः। ॐ सत्यात्मने नमः। ॐ सत्यभूताय नमः। ॐ सत्यपुरुषाय नमः। ॐ सत्यनाथाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्ययोगाय नमः। ॐ सत्यज्ञानाय नमः। ॐ सत्यज्ञानप्रियाय नमः। ॐ सत्यनिधये नमः। ॐ सत्यसंभवाय नमः। ॐ सत्यप्रभुवे नमः। ॐ सत्येश्वराय नमः। ॐ सत्यकर्मणे नमः। ॐ सत्यपवित्राय नमः। ॐ सत्यमङ्गलाय नमः। ॐ सत्यगर्भाय नमः। ॐ सत्यप्रजापतये नमः। ॐ सत्यविक्रमाय नमः। ॐ सत्यसिद्धाय नमः। ॐ सत्याच्युताय नमः। ॐ सत्यवीराय नमः। ॐ सत्यबोधाय नमः। ॐ सत्यधर्माय नमः। ॐ सत्याग्रजाय नमः। ॐ सत्यसन्तुष्टाय नमः। ॐ सत्यवराहाय नमः। ॐ सत्यपारायणाय नमः। ॐ सत्यपूर्णाय नमः। ॐ सत्यौषधाय नमः। ॐ सत्यशाश्वताय नमः। ॐ सत्यप्रवर्धनाय नमः। ॐ सत्यविभवे नमः। ॐ सत्यज्येष्ठाय नमः। ॐ सत्यश्रेष्ठाय नमः। ॐ सत्यविक्रमिणे नमः। ॐ सत्यधन्विने नमः। ॐ सत्यमेधाय नमः। ॐ सत्याधीशाय नमः। ॐ सत्यक्रतवे नमः। ॐ सत्यकालाय नमः। ॐ सत्यवत्सलाय नमः। ॐ सत्यवसवे नमः। ॐ सत्यमेघाय नमः। ॐ सत्यरुद्राय नमः। ॐ सत्यब्रह्मणे नमः। ॐ सत्यामृताय नमः। ॐ सत्यवेदाङ्गाय नमः। ॐ सत्यचतुरात्मने नमः। ॐ सत्यभोक्त्रे नमः। ॐ सत्यशुचये नमः। ॐ सत्यार्जिताय नमः। ॐ सत्येन्द्राय नमः। ॐ सत्यसंगराय नमः। ॐ सत्यस्वर्गाय नमः। ॐ सत्यनियमाय नमः। ॐ सत्यमेधाय नमः। ॐ सत्यवेद्याय नमः। ॐ सत्यपीयूषाय नमः। ॐ सत्यमायाय नमः। ॐ सत्यमोहाय नमः। ॐ सत्युसुरानन्दाय नमः। ॐ सत्यसागराय नमः। ॐ सत्यतपसे नमः। ॐ सत्यसिंहाय नमः। ॐ सत्यमृगाय नमः। ॐ सत्यलोकपालाय नमः। ॐ सत्यस्थिताय नमः। ॐ सत्यदिकपालाय नमः। ॐ सत्यधनुर्धराय नमः। ॐ सत्याम्बुजाय नमः। ॐ सत्यवाक्याय नमः। ॐ सत्यगुरवे नमः। ॐ सत्यन्यायाय नमः। ॐ सत्यसाक्षिणे नमः। ॐ सत्यसंवृताय नमः। ॐ सत्यसम्प्रादाय नमः। ॐ सत्यवहनये नमः। ॐ सत्यवायुवे नमः। ॐ सत्यशिखराय नमः। ॐ सत्यानन्दाय नमः। ॐ सत्याधिराजाय नमः। ॐ सत्यश्रीपादाय नमः। ॐ सत्यगुह्याय नमः। ॐ सत्योदराय नमः। ॐ सत्यहृदयाय नमः। ॐ सत्यकमलाय नमः। ॐ सत्यनालाय नमः। ॐ सत्यहस्ताय नमः। ॐ सत्यबाहवे नमः। ॐ सत्यमुखाय नमः। ॐ सत्यजिह्वाय नमः। ॐ सत्यदंष्ट्राय नमः। ॐ सत्यनासिकाय नमः। ॐ सत्यश्रोत्राय नमः। ॐ सत्यचक्षसे नमः। ॐ सत्यशिरसे नमः। ॐ सत्यमुकुटाय नमः। ॐ सत्याम्बराय नमः। ॐ सत्याभरणाय नमः। ॐ सत्यायुधाय नमः। ॐ सत्यश्रीवल्लभाय नमः। ॐ सत्यगुप्ताय नमः। ॐ सत्यपुष्कराय नमः। ॐ सत्याधृदाय नमः। ॐ सत्यभामावतारकाय नमः। ॐ सत्यगृहरूपिणे नमः। ॐ सत्यप्रहरणायुधाय नमः।